ನಮಸ್ಕಾರ ಸ್ನೇಹಿತರೆ ವಂಶಿಕಮನ ಚಾನೆಲ್ಗೆ ಎಲ್ಲರಿಗೂ ಸ್ವಾಗತ ಕೊನೆ ಸೋಮವಾರದ ತುಳಸಿ ಮಾತೆಗೆ ನಿರ್ಲಿಕೈ ಹಾರತಿ ದಾಮೋದರ ಶ್ಲೋಕ न्तर्गवरूपा जय विश्रवसंस्तुत विध्वंसि जय कंसारेयदु कुलतिलका जय वृन्दावनचर देवेश जय गोवर्धनधर वत्सारे धेनुकभञ्जन जय कंसारे नायक जय गोविन्द जय खगवरवाहन जयपीठारे जयमुरभञ्जन पार्थसखे त्वम् भौमविनाशक दुर्जन हारि पालक जय देवेश शुभगुणगणपूरितविश्वेश जयपुरुषोत्तमनित्यविबोधा भूमिभरान्तककारणरूप जय देव वरेण्या। विधिभवमुखसुरसतसुवन्दितसच्चरणाम्भुजकञ्जसुनेत्रा सकलसुरासुरनिग्रहकारि पूतनि मारणजय देवेश यद्भ्रूविभ्रममात्रा तदिदम् आकमलासनशम्भुविपाद्यम् सृष्टिस्थिल सर्विचरवल जय भो जय भंजन भंजनमूर् जय गोपीकुचकुंकुमितांगाली पालन जय भो जय गोपीजनरंजन जय भो जय रासोत्सवरतलक्ष्मीषा सततसुखार्णव जय कञ्जाक्षा जय हरणानवनीतस्य सुरेश बालक्रीडनपरजय मुनिवरवन्दितपदपद्मेश कालि अफणिफणमर्दन जय भो विजपत्न्यर्पित मत्सि विभोन्नं क्षीराम्बुधिकृतनिलयन देव वरद महाबल जय जय दुर्जन मोहन सज्जन जय युग कृतदुर्जन विध्वंसिन् जय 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 भो जय विश्वात्मन् इति मन्त्रम् पठेन्नेव कुर्यान्नीराजनं बुधः घटिकद्वयशिष्टायां स्नानं कुर्याद्यथाविधि अन्यथा नरकं याति यावदिन्द्राश्चतुर्दश इति कार्तीकदामोदरस्तोत्रं का सम्पूर्णं श्रीदामोदरार्पणमस्तु धन्यवादलु